श्री गणेशाय नमः। अथ श्री हनुमत् पंचरत्न स्तोत्रम्। सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कंदर्पवश्यं कमलमनहरं शाकनिकालरूपं रं रामदूतं रणगजदमितं रावणच्छेददक्षं बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बं मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् क्षेम तत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपं कंदरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कंदरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कंदर्पवश्यं कमलमनहरं शाकनिकालरूपं रं रामदूतं रणगजदमितं रावणच्छेददक्षं बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम्
उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमतिज जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कंदरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं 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 सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनां हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमतिज जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कंदरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं
वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् क्षेम तत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनाम् देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं रामदूतं रणगजदमितं रावणच्छेददक्षम् बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम्
मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कंदरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं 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 सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रम् तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् शं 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 क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम्
त्वं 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 वेद तत्त्वं बहुरिच यजुषं सामचार्थस्वरूपम् कं कं कंदने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् क्षं शं क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेद तत्त्वं बहुरिच यजुषं सामचार्थस्वरूपम् कं कं कंदने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं
तां त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् क्षं शं शं क्षिप्रवेगं क्रमतिजलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कन्दरे त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् क्षं शं शं क्षिप्रवेगं क्रमतिजलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे
दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कंदने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम् सं सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं वं विश्वरूपं हहहशितं गर्जितं मेघछत्रं तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपम् कं कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपम् रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षम् बं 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 बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बम् मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनाम् हुं हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यम् दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपम् क्षं शं क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गम् शैं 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपाम् ह्रां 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 ह्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपम् त्वं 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 वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपम् कं कं कंदने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ॐ ॐ ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर
मनशिरः पीडने नासकत्वम् सां सिद्धिनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं विश्वरूपं हहहर्षितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकनिकालरूपं रं रामदूतं रणगजदमितं रावणच्छेददक्षं बं बालरूपं नदगिरिचरणं कम्पितं सूर्यबिम्बं मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकनीनां हुंकारबीजं हनति हनुमत्तं हन्यते शत्रुसैन्यं दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम् उच्चाटितं वै सकलभुवतलं योगनिवृन्दरूपं शं क्षिप्रवेगं क्रमति जलधिं ज्वालितं रक्षदुर्गं क्षेम तत्त्वं धनुरुहकुलं मुच्यते बिम्बकारम् कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपां भ्रासतत्त्वं त्रिभुवनरचितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं वेदतत्त्वं बहुरिचयजुषं सामचार्थस्वरूपं कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं खड्गहस्तं झटिति भुवितले त्रोटितं नागपाशम् ओंकाररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये डाकनी शाकनीनां देशे विस्फोटकानां ज्वर मनशिरः पीडने नाशकत्वम्